श्रीगुरुभ्यो नमः ॐ तत्सत् ॐ एकदन्तं महाकायं लम्बोदरङ्गजाननं विघ्नविनाशकं देवं हिरम्भं प्रणमाम्यहम् ॐ गुरुर्ब्रह्मा गुरुर्विष्णुगुरुर्देवमहेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः ॐाशूलहलानि शङ्खमुषले चक्रं धनुःसायकं हस्तब्जैर्दधतिङ्घनन्तविलशच्चैतांशुतुल्यप्रभां गौरीदेहसमुद्भवाङ् त्रिजगतामाधारभूताम् महापूर्वामत्र सरस्वतीमनुभजे शुम्भादि दैत्यार्दिनीं ॐ सिंहस्था शशिशेखरा मरकतप्रख्या चतुर्भुर्भिजयी शङ्खं चक्रधनुसरंश्च दधति नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहारकङ्कनरनत्कञ्चिक्कनूपुरा दुर्गा दुर्गति भवतुनो रत्नो नो ओम ओ नारायणी स्तुति देवी प्रपन्नार्ति हरे प्रसीद जगत अखिलस्य प्रसीद विश्वेश्वरी पाहि विश्वं त्वमीश्वरी देवीचराचरस्य आधारभूता जगतस्त्वमेकमहिषरूपेण यतः स्थितासि अपङ्पस्थितया त्वयि तत् अप्यते कृतस्नमलङ्घ्यवीर्ये त्वं वैष्णविशक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया देवी समस्तमे समस्तमेतत्त्वं वै प्रसन्ना भूवि मुक्तिहेतुः विद्या समस्तास्तव देवि भेदः स्त्रियः समस्ता सकलजगत्सु त्वयि कयापूरितमं वै तत् काते स्तुतिः स्तव्यपरापरोक्तिः सर्वभूता यदा देवि स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुतये का वा भवन्तु परमक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणि नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनि विश्वस्य परतोषक्ते नारायणी नमोस्तु ते सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोस्तु ते सर्वस्यार्ति हरे देवी नारायणि नमोस्तु ते हंसयुक्ताभिमानस्थे ब्रह्माणि रूपधारिणी कौशाम्भक्षरिके देवी नारायणि नमौस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरीस्वरूपेण नारायणि नमौस्तुते मयूरकुक्कुटवृत्ते महाशक्तिधरे नघे कौमारिरूपसंस्थाने नारायणी नमौस्तुते शङ्खचक्र गदाशारङ्ग गृहीतपरमायुधे नारायणि नारायणी नमौस्तुते गृहीतोग्रमहचक्रे दंष्ट्रोद्धृतवसुन्धरे वराहरूपि निशिवे नारायणी नमौस्तुते नृसिंहरूपेणग्रेण हन्तुं धृत्यङ्कृतद्य मे त्रैलक्यत्राणसहिते नारायणी नमौस्तुते महावज्रे सहस्रनयनज्वले वृत्र प्राण हर चंद्रिय नारायणी नमस्त शिवदूतिस्वेना हतद्यमे घोरूपे महारावे नारायणी दंष्ट्राकराल वदने शिरो विभूषने मुंड मथने मुंडमथनेायणी नमस्तु ते लज्जे महाविद्य श्रद्धे पुष्टि ध्रुवे महामाये महा नारायणी नमस्तु मेधे सरस्वती वरे भूति भूतिभाभ्रभितामसी नियते त्वं प्रसीदे से नारायणी नमोस्तु सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनि नमौस्तुते ज्वालाकरालमत्युग्रमशेषासुरसुदनं त्रिशूलं पातु नो भीतेर्भद्रकालीनमौस्तु ते हीनस्ति दैत्यतेजांशी स्वनेनापूर्यया जगत् सा घंटा पातु नो देवी पापेभ्यो न सुतानिवः असुर आश्रिग बसा पंक चर्चितस्ते करज्वलः शुभायो खड़ग भवतु चंडिके त्वग्नता वयम् रोगानशेषान पहंशी तुष्टा रुष्टा तु कामं मश्रिता निपन्न तामश्रिता ह्यश्रयता प्रयां एतंक्रीत यद्यधर्मद्वीषांगी महासुरानेकैर्बुधात्मूर्तिम्बिकेतरो विद्यासु शस्त्रु विवेकदीपेजवादेशक्यु चौकाद ममत्वगर्ते अति महांधकारे बिभ्रामयत्येतदतीव विश्वम् रक्षांशी यथोग्रवीशाश्च तो नागा यत्रारयो दश्युवलानि यत्र दावानल यत्र तताब्धि मध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वम् विश्वेशवन्द्या भवति भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्रहा देवी प्रसीद नो नोऽरिभीतेः नित्यं यथा सुरपदादधुनैव सद्यः पापानि शर्वजगतां च समग्नयाश उत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीदवतां देवी विश्वार्तिहारिणी त्रैलक्यवासीनाड्ये लोकानं बरदा भव इति श्री मार्कण्डेय पुराणे देवी महात्म्ये नारायणी स्तुति समाप्तम् ओम तत्सत् ओम यदाक्षरं परिभ्रष्टं मात्रहीनं च यद्भावेत पुरुनां भावतु दत्तरं वं त्वप्रसादत्